अभिवादये। अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीटी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। भारतीय रेल विभागाय अद्य ऐतिहासिकं दिनम्। प्रधानमन्त्री नरेन्द्र मोदी बीकानेरधरातः देशे पुनर्विकसितानां 3,100,संख्याकानाम् अमृत रेल स्थात्राणां कुर्यात् उद्घाटनम्। 68,000,कोटिरूप्यकान्वितानां विकासपरियोजनानाम् अपि कुर्यात् समारम्भम् असौ। पाकिस्तानदेशम् आलक्ष्य अद्य प्रभृति भारतस्य सविशेषं कूटनीतिकः प्रहारः। संजय झाः प्रतिनिधिमण्डलेन समं जापानदेशं प्राप्तवान्। तत्रैव श्रीकान्त शिन्दे इत्येतस्य समूहः संयुक्तारबामीरातदेशे आतङ्कवादविरुद्धम् उपस्थापयिष्यति भारतस्य मतम्। वक्फ संशोधन विधेः पक्षे केन्द्रप्रशासनस्य शीर्षन्यायालये तर्कोपस्थापनम्। वक्फ मण्डले मुस्लिम धर्मेतरजनानां समावेशनं समुचितं प्रतिपादितं तावत् केन्द्रप्रशासनेन विधिं विरुध्य समाह्वानपरासु याचिकासु अद्य अपि भवेत् तत्र वादश्रवणम्। अन्ताराष्ट्रियवार्तासु व्हाइट हाउस इत्यत्र संयुक्तराज्य अमेरिका दक्षिणाफ्रिकादेशयोः राष्ट्रपत्योः मध्ये गभीरा मन्त्रणा सञ्जाता। ट्रम्प इत्येषः उक्तवान् दक्षिणाफ्रिकादेशे सञ्जातः श्वेतनरसंहारः। तत्रैव रामाफोसा इत्येषः उक्तवान् अश्वेताः अपि हिंसाक्रान्ताः। अथ राजधानीं दिल्लीं समेत्य उत्तर-पश्चिम-दिग्वर्ति भारते तीव्रतरझञ्झावातप्रकोपः। वृष्ट्युपलवृष्टिभ्याम् अनेकेषु स्थलेषु पतिताः वृक्षाः। विमानपरिचालने अपि दृष्टिङ्गतः दुष्प्रभावः। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य राजस्थानस्य बीकानेरस्थलं गच्छति। प्रधानमन्त्री अमृत भारत रेल स्थात्र योजना इत्येतस्याः अन्तर्गतम् 18 राज्यानाम् अथ केन्द्रशासितप्रदेशानां पुनर्विकसितानां 86 जनपदानां 3,100 संख्याकानां रेल स्थात्राणाम् अपि असौ तत्र उद्घाटनं कुर्यात्। एषः भारतीय रेल विभागस्य आधुनिकीकरणदिशि एकः ऐतिहासिकः उपक्रमः अस्ति। एतानि अमृत रेल स्थात्राणि अत्याधुनिकसुविधा संवलितानि भविष्यन्ति। सम्पर्कसमेधनदिशि अस्माकं संस्कृतेः च सम्प्रसारदिशि अपि एतानि रेलस्थात्राणि महत्त्वपूर्णानि भविष्यन्ति। एतेन सममेव प्रधानमन्त्री मोदी तत्र भूयोपि 68,000,कोटिरूप्यकान्वितानाम् अनेकासां विकासपरियोजनानां लोकार्पणं शिलान्यासमपि कुर्यात्। एतासु परियोजनासु रेलमार्ग विद्युज्जल नवीकरणीयोर्जा क्षेत्राणि सम्मिलितानि सन्ति। तावत् अमृत रेल स्थात्राणाम् उद्घाटनम् आलक्ष्य प्रधानमन्त्री नरेन्द्र मोदी सामाजिके सञ्जालपटले एक्स इत्यत्र स्वीयं सन्देशं प्रकाशितवान्। असौ लिखितवान् यत् भारतीय रेल विभागाय दिनम् इदम् ऐतिहासिकम् अविस्मरणीयं च भविष्यति। राजस्थानस्य बीकानेरस्थले प्रातः 11:30 साम्प्रतं यावत् पुनर्विकसितानां शताधिकामृत रेल स्थात्राणाम् उद्घाटनसौभाग्यं प्राप्स्यामि अहमिति। एतेन उपक्रमेण देशवासिभ्यः रेलयात्रा इतोपि सुविधा संवलिता भविष्यति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अद्यतनीं राजस्थानयात्राम् उद्दिश्य रेलमन्त्री अश्विनी वैष्णवः राजस्थानस्य देशनोक इत्याख्यम् अमृत रेल स्थात्रम् उपेत्य जायमानाः सज्जताः समीक्षितवान्। अत्रान्तरे रेलमन्त्री उक्तवान् यत् आगाम्यष्टमासेषु देशे शतसंख्याकानाम् अन्येषामपि अमृत रेल स्थात्राणां निर्माणं भविष्यति। तत्रैव 27,200 यावत् 500 रेल स्थात्राणि अपि विकास्यमानानि भविष्यन्ति। बहुत ही खुशी की बात है, बहुत ही हर्ष की बात है कि हमारे देश में 1300 स्टेशनों को नवनिर्मित करने का माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी ने जो संकल्प लिया है, उसमें पहला बैच 103 स्टेशंस का, उसका इनॉग्रेशन माननीय प्रधानमंत्री जी
राजस्थान में देशनोक की इस पवित्र भूमि से, वीरों की इस भूमि से इनॉग्रेशन करेंगे। और ये पहला बैच है। अगले 8 महीनों में और 100 स्टेशन तैयार हो जाएंगे और 2027 तक 500 स्टेशन बन के रेडी हो जाएंगे। आपने देखा होगा हर एक जगह पे स्टेशन को यथासंभव लोकल आर्किटेक्चर, वहाँ की कला और लोगों के साथ मिलजुल के बनाने का एक प्रयास किया गया है। यहाँ पे देशनोक पे आप देखेंगे पूरा आर्किटेक्चर, यहाँ पर हमारी इस पवित्र भूमि के जो आर्किटेक्चर है उसी स्थापत्य कला से बनाया गया है। और हर जगह यात्रियों की सुविधा का विशेष ध्यान रखा गया है, चाहे वेटिंग एरिया हो, चाहे डॉर्मिटरीज हो, चाहे प्लेटफॉर्म्स की व्यवस्था हो, चाहे बाहर सर्कुलेशन एरिया हो, हर जगह यात्रियों की सुविधाओं पर विशेष ध्यान दिया गया है। अद्य प्रभृति पाकिस्तानदेशमालक्ष्य भारतस्य सविशेषं कूटनीतिकः प्रहारः प्रत्यक्षतः प्रारभेत। जेडीयू इत्येतस्य दलस्य सांसदस्य संजय झा इत्येतस्य नेतृत्वयुतं प्रतिनिधिमण्डलं तत्र देशानां यात्रामुद्दिश्य तावत् जापानदेशं प्राप्तवान्। तावत् श्रीकान्त शिन्दे इत्येतस्य समूहः अपि संयुक्तारबामीरातदेशे आतङ्कवादविरुद्धं भारतस्य मतम् उपस्थापयिष्यति। वक्फ विधिं विरुध्य समाह्वान परासु तावत् याचिकासु अद्यापि शीर्षन्यायालये वादश्रवणं भवेत्। अत्र क्रमे वक्फ संशोधन विधेः पक्षे केन्द्रप्रशासनं शीर्षन्यायालये तर्कोपस्थापनं कुर्यात्। एतस्यां याचिकायां केन्द्रप्रशासनेन वक्फमण्डले मुस्लिम धर्मेतरजनानां समावेशनं तावत् समुचितं प्रतिपादितमस्ति। भारतस्य उपराष्ट्रपति जगदीप धनखड़वर्यः गतदिने गोवाराज्यस्य यात्रावधौ राज्यपालस्य PS श्रीधरन पिल्लै इत्येतस्य अथ मुख्यमन्त्रिणः प्रमोद सावन्तस्य उपस्थित्यां भारतीय तटरक्षकबलस्य अधिकारिभिः सैनिकैः च समं संवादं कृतवान्। भारतीय तटरक्षकस्य महानिरीक्षकः अभिषेक शर्मा उपराष्ट्रपतिं गोवाराज्यस्य तटे भारतीय तटरक्षकबलस्य सञ्चालनादिविषये च सूचितवान्। अत्रान्तरे उपराष्ट्रपतिः सामुद्रिकसुरक्षायै भारतीय तटरक्षकबलस्य प्रयासान् अपि प्रशंसितवान्। छत्तीसगढ़ राज्यस्य नारायणपुर जनपदे सुरक्षाबलीयैः 27 नक्सलवादिनः मारिताः। एतस्मिन् च संघर्षे सुरक्षाबलीयः एकः वीरभटः अपि दिवङ्गतः। दन्तेवाड़ा, नारायणपुर, बीजापुर जनपदानां सीमवर्तिनि अबूझमाड़ इत्याख्ये क्षेत्रे ह्यः प्रातः एव सुरक्षाबलीयानां नक्सलवादिनां च मध्ये संघर्षः आरब्धः आसीत्। अत्र संघर्षे नक्सलवादिनां केचन नायकाः अपि हताः इति विशेषतः अवधातव्यम्। भाजपादलीयः प्रवक्ता सुधांशु त्रिवेदी तावत् छत्तीसगढ़राज्ये नक्सलवादिनां विरुद्धं जातं सुरक्षाबलीयानां सफलं विशेषाभियानम् अवलम्ब्य सबलं संसूचितवान् यत् अग्रिमवर्षं यावत् नक्सलवादिनाम् आतङ्कस्य समापनसम्बद्धायाः प्रशासनस्य प्रतिबद्धतायाः भागत्वेन एतदभियानं समीक्षणीयम् इति। यदर्थं प्रधानमन्त्री नरेंद्र मोदी अथ केंद्रीय गृहमंत्री अमित शाह अथ छत्तीसगढ़ राज्यस्य मुख्यमंत्री विष्णुदेव सायः च वर्धापनपात्रतां भजन्ते इति। अपरत्र भाजपा इत्येतेन दलेन पश्चिमबंगालराज्यस्य मुर्शिदाबाद जनपदे जातं हिंसाप्रकरणम् आधृत्य ममता बनर्जी नेतृत्वयुतं प्रशासनं वाचा सबलं प्रहृतं। तावदेतस्मिन् प्रकरणे न्यायालयघटितस्य विशेषान्वीक्षणदलस्य प्रतिवेदनप्रस्तुतेः परं तृणमूल कांग्रेस इत्येतस्य दलस्य प्रशासनिकी सनातनविरोधिनी निर्ममता कुप्रवृत्तिः वा समक्षमागता इति भाजपादलीयः प्रवक्ता सुधांशु त्रिवेदी सविशेषं स्पष्टीकृतवान्। SIT की रिपोर्ट आने के बाद पश्चिम बंगाल की तृणमूल कांग्रेस सरकार की हिंदू विरोधी निर्ममता अपने पूरे विद्रूप रूप में सामने आती हुई दिखाई पड़ रही।
भाजपादलीय प्रवक्त्रा सुधांशु त्रिवेदिना उक्तं यत् ममता बनर्जी इत्यसौ तृणमूल कांग्रेस इत्येतस्य दलस्य नेतॄणां विरुद्धं कदा यथोचितं पदक्षेपं विधास्यति इति। पश्चिम बंगाल की मुख्यमंत्री ममता बनर्जी जी से पूछना चाहता हूं कि उनके ममतामयी हृदय में कब वह करुणा जागेगी कि वो अपने इन नेताओं पर कार्रवाई करेंगे। भारतीय लेखिका अथ कार्यकर्त्री बानु मुश्ताक इत्यसौ हार्टलैम्प इत्याख्याय स्वलघुकथासङ्कलनाय वैश्विकं बुकर इत्याख्यं प्रसिद्धं पुरस्कारं विजित्य इतिहासं सृष्टवती। कन्नडभाषायां लिखितम् एतत् प्रथमं पुस्तकं यदाश्रित्य प्रतिष्ठितः पुरस्कारः एषः केनचित् प्राप्तः अस्ति। ध्यातव्यमस्ति यत् हार्टलैम्प इत्याख्यस्य लघुकथासङ्कलनात्मकस्य एतस्य पुस्तकस्य कथानाम् आङ्ग्लभाषायाम् अनुवादः दीपा भास्ति इत्यसौ कृतवती। दीपा भास्ति इत्यसौ अपि लेखिकया सहैव विशिष्टः प्रतिष्ठितः च एषः पुरस्कारः प्रदत्तं गतः। जनसञ्चारमाध्यमेषु गतकतिपयसप्ताहेभ्यः सिङ्गापुर हाङ्काङ्ग् देशयोः कोविड-19 इत्येतस्य संक्रामकरोगस्य प्रकरणानां पुनरपि विशेषतः प्रकाशनम् आरब्धमस्ति। प्रारम्भिकसूचनानुसारम् अधिकानि प्रकरणानि न तथा गम्भीराणि, असामान्यप्रसारः अपि एभिः प्रकरणैः न जायमानः। तथापि प्रकरणानि एतानि आलक्ष्य भारतस्य स्वास्थ्यसेवा महानिदेशालयस्य नाम DGHS इत्येतस्य अध्यक्षतायां समीक्षोपवेशनम् आयोजितम् अभवत्, यस्मिन् भारते वर्तमानसमये कोविड-19 इत्येतेन सम्बद्धा स्थितिः नियन्त्रणे अस्ति इति निष्कर्षः वाप्तः। ज्ञातव्यमस्ति यत् एतस्य वर्षस्य मे मासस्य 29 दिनाङ्कं यावत् भारते कोविड-19 इत्येतस्य रोगस्य सक्रियप्रकरणानां संख्या केवलं 57,200 अस्ति, यत् देशस्य विशालजनसङ्ख्याम् अभिलक्ष्य अतीव न्यूना इत्येव वक्तुं शक्यते। तत्रापि एतानि प्रकरणानि अधिकगम्भीराणि न सन्ति, यतः एते रोगिणः न चिकित्सालयं यावत् प्रवेष्टुं योग्याः स्वीकृताः सन्ति। महाराष्ट्रस्य मुम्बै महानगरं समेत्य अनेकेषु स्थलेषु प्रचण्डवृष्टेः अनन्तरं गतसायं दिल्ली तन्निकटवर्तिक्षेत्रेषु अपि तीव्रतरझञ्झावातप्रकोपः दृष्टिं गतः। वृष्ट्युपलवृष्टिभ्याम् अनेकेषु स्थलेषु तावत् वृक्षाः अपि अनेके पतिताः। एतस्य तीव्रतरझञ्झावातप्रकोपस्य दुष्प्रभावः विमानपरिचालने अपि दृष्टिं गतः। इंडियन प्रीमियर लीग इत्याख्यायां प्रथितायां क्रिकेट प्रतियोगितायां ह्यः मुम्बै इंडियन्स डेल्ही कैपिटल्स इत्येतयोः दलयोः मध्ये प्रतियोगितादृष्ट्या विशेषसङ्घट्टः सञ्जातः। उभे अपि दले स्पर्धाम् एतां विजित्य अन्तिमचतुर्दलेषु स्वकं प्रवेशं सुनिश्चेतुं क्रीडां प्रारभताम्। यत्र मुम्बै इंडियन्स इत्येतद्दलं डेल्ही कैपिटल्स इत्येतद्दलं सप्रभुत्वं 69 धावनाङ्कैः पराजितवत्, तत्र स्पर्धाक्रीडकरूपं सम्मानं मुम्बै इंडियन्स इत्येतस्य सूर्यकुमार यादवः स्वविशेषप्रदर्शनबलात् अर्जितवान्। एतेन विजयेन सहैव मुम्बै इंडियन्स इत्येतद्दलं गुजरात टाइटन्स, रॉयल चैलेंजर्स बेंगलुरु, पंजाब किंग्स इत्येतेभ्यः त्रिभ्यः दलेभ्यः परम् अत्र प्रतियोगितायाम् अन्तिमचतुष्के स्वस्तावत् स्थानं प्राप्नुवन् इति अवधातव्यतथ्यम्। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।